ॐ श्री गणेशाय नमः। अथ श्री हनुमान अष्टकम्। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम्। एतद् विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिहि त्वत्त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवाबुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ताभयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां। बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम् एतद् विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम्। एतद् विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिहि त्वत्त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति। जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम्। एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वं करहो प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम् एतद् विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वं करहो प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं। सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम्। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरा त्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तव ममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम्। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तराम्। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं वीरा त्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीर त्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः। हनुमान् दुष्टदलनः सदा विजयते तराम्। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवाबुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः। आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वत्त्वयकानहार्यम्। एतद् विचार्य हरसङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः। हनुमान् दुष्टदलनः सदा विजयते तराम्। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवाबुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवममुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नाम युक्तां। हत्वा रिपून् रिपुपुरं हतवान् कृशानौ। जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं कपिलदेवा बुधानुकृतं तथा सुरगिरा भयदं सकलार्थदं। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसदद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीय तं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयन् जनकजा स्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षित समुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपून् रिपुपुरं हतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाचलं त्वमुदपाटय औषधार्थम् आनीय तं विहितवान् सुमन्तमाशु जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य प्रीतिनां मुमुहे खरारिः आनीय नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवाननिलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह त्वयकानहार्यम् एतद् विचार्य हर सङ्कटमाशु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गुलवान् शुचिः हनुमान् दुष्टदलनः सदा विजयते तरां। हनुमदष्टकमेतदनुत्तमं सुकविभक्तसुधेतुलसे कृतं। कपिलदेवाबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्।